शिवाय नमः। ललाटाग्नि गौर्यै नमः। नासावं षण्मुखाय नमः। नासापुरे पवन। जिह्वाय वरुणाय नमः। ओंकारे सरस्वती नमः। गण्डयो मासपक्षेभ्यां नमः। ओष्ठे सन्ध्याक्रियाय नमः। ग्रीवाय इन्द्राय नमः। गणकमले रक्षेभ्यो नमः। उरसि सभ्येभ्यो नमः। जङ्घयो धर्माय नमः। तिरमध्ये गन्धर्वाय नमः। पुराग्रेषु पन्नगेभ्यो नमः। पुरपार्श्वभुसरगणेभ्यो नमः। पृष्ठैकारसरुद्रेभ्यो नमः। सर्पसन्धिषु वसुभ्यो नमः। शोणितटे पितृभ्यो नमः। पुच्छे सोमाय नमः। अर्धरात्रिषु द्वारसादित्येभ्यो नमः। केशेषु सूर्यरश्मिभ्यो नमः। गोमूत्रे गङ्गाय नमः। गोमयि जमुनाय नमः। क्षीरे सरस्वती नमः। दध्ने नर्मदाय नमः। घृते वर्णाय नमः। रोमेषु त्रयत्रिंशकोटिदेवेभ्यो नमः। उदरे पृथिव्यै नमः। स्तनेषु चतुर्सागरेभ्यो नमः। सर्वशरीरे कामधेनवे नमः। ॐ पुष्पाञ्जलिः। गवां सममनास्ति धनं पृथिव्याः वहन्ति कर्षन्ति दहन्ति पापं तृणान् खादन् अमृतं स्रवन्ति विप्राय दद्यात् कुलमोद्धरन्ति। हि यज्ञधेनवी तव अभयचरणे भक्ति पुष्पांजलिं समर्पयामि। यज्ञधेनव समस्त नमस्कार करिम। ॐ जा लक्ष्मी सर्वभूतानां जा च विष्णुपदे स्थिता धेनुरूपेण सा देवी मम पापं व्यपहतु। समस्त करिवा मम पापं व्यपहतु, मम पापं व्यपहतु, मम पापं व्यपहतु। धेनु पूजा कर्म अच्छिद्रमस्तु। ॐ शलासोदरं द्वारसाग्र वासुदेव मन्त्रस्य प्रजापति ऋषि दैवी गायत्री छन्द वासुदेव देवता। ॐ सप्तधान्याभिमन्त्रण विनियोगः। ॐ नमो भगवते वासुदेवाय।